कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेंकटनाथाय श्रीनिवासाय मंगलम्। आपादमौलिपर्यन्तं गुरूणाम् आकृतिं स्मरेत् तेन विघ्नाः प्रणश्यन्ति सिद्ध्यन्ति च मनोरथाः। नमः सदसे सदस्पतिभ्यश्च। वयं तावत् कर्नाटकदेशादागताः तेलुगुभाषां न जानीमः। आङ्ग्लभाषापरिचयोपि अधिकतया नास्ति। अतः अत्रत्याः आन्ध्रदेशीयाः क्षम्यतामयं जनः इति निवेद्य संस्कृतभाषायामेव किञ्चित् वक्तुमिच्छामः। तिरुमल तिरुपति देवस्थानद्वारा महान् कार्यक्रमः एतावत्पर्यन्तम् आयोजितः वर्तते। सर्वेपि जानन्त्येव। प्रथमतः वेदोऽखिलो धर्ममूलम् इति वाक्यानुसारेण अखिलधर्मस्य मूलं वेदः। धर्मस्तावत् अवश्यं सर्वैः अपेक्षणीय एव। एकः महाकविः वदति, न केवलं कविः, सः क्षत्रियोपि राजासन्नपि एवं वदति, उच्चैर्गतिर्जगति सिद्ध्यति धर्मतश्चेत् तस्य प्रमा च वचनैः कृतकेतरैश्चेत् तस्य प्रकाशनदशा च महीश्वरैश्चेत् तानन्तरेण निपतेत् क्वनुमत्प्रणामः इति। अधुना सर्वेपि उन्नतस्थानम् अपेक्षन्ते, परन्तु उन्नतस्थानं कथं जायेत? धर्मद्वारा एव उन्नतस्थानं जायते। एकः नारिकेलवृक्षः अतीव ऊर्ध्वः सञ्जातः। शैशवे जलं पीत्वा खलु नारिकेलवृक्षः ऊर्ध्वः सञ्जातः। जलपानाभावे वृक्षस्य प्ररोहः एव न सम्भवति। एवं कश्चन पुरुषः उन्नतस्थाने वर्तते चेत् तस्य अस्मिन् जन्मनि वा जन्मान्तरे वा धर्माचरणम् अस्ति इत्येव अर्थः। विना धर्माचरणं कोऽपि उन्नतस्थानं न प्राप्नोति। धर्मस्य च निर्णयः केन जायते? वेदेन जायते। तिरुमल तिरुपति देवस्थानद्वारा प्रधानतया वेदसंरक्षणं कृतं। वेदसंरक्षणं कृतम् इत्यस्य अर्थः सर्वेषाम् औन्नत्यं सम्पादितमित्येव अर्थः। उन्नतिस्थानं खलु धर्मेण। धर्मस्य निर्णयः वेदेन। तिरुपति देवस्थानद्वारा वेदिक यूनिवर्सिटी इति महाविश्वविद्यालय एव स्थापितः वर्तते। एवं वेदपरिरक्षणा सभा इत्यपि काचन सभा स्थापिता वर्तते। पूर्वम् अधुनापि स्यात्। वयं सर्वे तत्र परीक्षायाम् उत्तीर्णाः। वेदशास्त्रागमविद्वत्सदस् इति काचन संस्था आसीत्। वेदपरिरक्षणं शास्त्रपरिरक्षणं सर्वेषामपि धर्माणां परिरक्षणं
देवस्थानेन कृता, गोशाला अपि कृता वर्तते। गौः किल माता, समस्तजगतः माता इति परिगण्यते गौः। मातुः क्षीरं कतिचित् वर्षपर्यन्तं पीयते, परन्तु गोमातुः क्षीरन्तु मरणपर्यन्तमपि पीयते। तादृशं स्थानं गोः वर्तते। एवञ्च अतीव महत्त्वं स्थानं प्राप्नोति गौः। मातुरपि अधिकतया गोः स्थानमस्ति। मातुस्थानं कियद्वर्षपर्यन्तमेव, परन्तु गोः क्षीरं मरणपर्यन्तम् अपेक्षते, सर्वैरपि अपेक्षते, मरणकालेपि अपेक्षते। तादृशं स्थानम् अस्ति इति कृत्वा गोपरिरक्षणं क्रियते, गोशाला क्रियते देवस्थानेन। एवम् अतीव महान्ति कार्याणि देवस्थानद्वारा कृतानि वर्तन्ते, करणीयानि च वर्तन्ते।